ओके हरे नमः। ओम गति सामान्यात् ओम इत्युक्तम् एवञ्च वेदस्य याश्च शाखाः सन्ति तासु सर्वास्वपि शाखासु जगज्जन्मादि विषये कारणं किम्? कारणं विष्णुरेव इति सर्वास्वपि शाखासु एतदेव उच्यते। अतः अत्र सूत्रे एतदुक्तम् ओम गति सामान्यात् ओम गतेः ज्ञानस्य ज्ञानस्य नाम परमात्म विषयक ज्ञानस्य परमात्म विषयक ज्ञानं कस्मात् भवति? वेदादेव भवति। एवञ्च विभिन्न शाखासु भगवद्विषयकं यत् ज्ञानम् अस्माकं जायते तत् ज्ञानं तस्य ज्ञानस्य सामान्यात् एकरूपत्वं वर्तते। तस्मात् जन्मादि जगज्जन्मादि कर्ता कः इति चेत् विष्णुरेव। अन्यं यङ्किञ्चिदपि पुरुषं स्वीकृत्य जगज्जन्मादि कारणत्वं वेदशाखासु न उपलभ्यते। तदेव उत्तरत्र भाष्ये उक्तम्। सर्वे वेदा युक्तयः सुप्रमाणाः ब्राह्मं ज्ञानं परमं त्वेकमेव प्रकाशयन्ते न विरोधः कुतश्चित् वेदेषु सर्वेषु तथेतिहासे इति पैङ्गिश्रुतेः। पैङ्गिश्रुतिः इति काचित् श्रुतिर्वर्तते, तत्र एतदेव उक्तम्। अतः गतेः ज्ञानस्य सामान्यात् साम्यमेव इत्यर्थः। अस्य अर्थः कः? सर्वे वेदाः युक्तयः सुप्रमाणाः, सर्वे वेदाः युक्तयः तथा अत्युत्तम प्रमाणग्रन्थाः अनन्तरं अथवा सप्रमाणाः युक्तयः पुरस्कृताः युक्तयः एवम् इतिहासग्रन्थाः सर्वेपि पुनः ब्रह्माणं उद्दिश्य एकमेव ज्ञानम् उत्पादयन्ति। तथैव वेदः इतिहासः तत्रापि ब्रह्मज्ञानविषये विरोधः नास्ति इति पैङ्गिश्रुतिः वदति। अतः ब्रह्मज्ञानं यज्जायते वेदशाखाभ्यः तत् ज्ञानम् एकरूपमेव वर्तते। अतः यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्त्यभिदं विशन्ति तद्विजिज्ञासस्व तद्ब्रह्मेति इति यदा कथ्यते तत्रापि एतदेव उच्यते, अन्यत् किमपि नोच्यते। अतः सर्वत्रापि भगवद्ज्ञानविषये एकरूपत्वं वर्तते। अतः जगज्जन्मादिकारणत्वं साक्षात् विष्णोरेव इत्यर्थः। तथैव अस्य विवृतिः एवं वर्तते। भाष्ये मध्वभाष्ये एवमुक्तं पैङ्गिश्रुतिः एवं वदति। सर्वे वेदाः सुट्टप्रमाणं मूलभूतं व्यासान्ताः युक्तयः इतिहासश्च ब्रह्मविषयम् एकविधमेव ज्ञानम् उत्पादयन्ति। ब्रह्मविषये एकविधमेव ज्ञानम् उत्पादयन्ति, न पुनः वेदादिषु कश्चिद्विरोधः अस्ति इति श्रुत्या स्वयम् एव सर्वशाखाद्युत्पाद्य ज्ञानस्य एकविधत्वकथनात्। एवञ्च सर्वशाखासु यत् ज्ञानं जायते अथवा सर्वशाखाभ्यः यत् ज्ञानं जायते तज्ज्ञानं कीदृशं भवति? एकरूपमेव भवति, साम्यं भवति इत्यस्मिन् विचारेपि श्रुतिः एव प्रमाणमस्माकं। पैङ्गिश्रुतिः एव एतद्वदति, न कासुचित् शाखासु अन्यथा उच्यते। अतः कासुचित् वेदशाखासु अन्यस्य जगत्कारणत्वम् उच्यते वा? तथा न उच्यते। यतः गतेः सामान्यात्
ज्ञानस्य एकविधत्वात् इत्यर्थः। एवं ब्रह्मणः अतः ब्रह्मणः अवाच्यत्वं नास्ति। तदेव शास्त्रयोनि इत्युक्तम्। शास्त्रं योनिः ज्ञप्तिकारणम्। तज्ज्ञानजननं कस्मात् भवति? ब्रह्मणः अर्थात् साक्षात् विष्णोः ज्ञानम् अस्माकं कस्मात् उत्पद्यते इति चेत् शास्त्रादेव। अतएव तत्र उक्तम् ओम शास्त्रयोनित्वात् ओम इति उक्तम्। अतः पुनः सिंहावलोकन्यायेन निर्गुणस्य ब्रह्मणः वाच्यत्वं युक्त्यन्तरेण प्रतिपादयत् सूत्रम् उपन्यस्य तदुपात्तश्रुतिमेव उदाहरति ओम श्रुतत्वाच्च ओम इति उत्तरसूत्रे। यथा सिंहः अग्रे गच्छति, किञ्चित् दूरं गत्वा पुनरेकवारं पृष्ठतः तत् पुनः पश्यति, यथा तस्य सिंहावलोकनन्यायः इत्युच्यते। दूरं गत्वा पुनः यावद्दूरम् आगतमस्ति मया इति पुनः एकवारं तत्रैव स्थित्वा केवलं ग्रीवाम् एव पृष्ठतः कृत्वा सिंहः पश्यति। सिंहावलोकनन्यायः इत्यर्थः। तद्वदेव एवञ्च एतदुच्यते अस्माभिः। ब्रह्मणः निर्गुणब्रह्मणः वाच्यत्वम् उक्तम्। तद्वाच्यत्वमेव पुनः इदानीम् उत्तरस्मिन् सूत्रे युक्त्यन्तरेण प्रतिपादनं क्रियते। एवञ्च श्रुतिः एव वर्तते इति ओम श्रुतत्वाच्च ओम इति सूत्रम् उत्तरत्र वर्तते। श्रुतत्वाच्च इत्यस्य अर्थः कः इति चेत् श्रुतौ एको देवः इत्यादि श्रुति प्रतिपाद्योपि सः कः विष्णुः। श्रुतत्वाच्च श्रुति प्रतिपाद्यत्वाच्च ब्रह्म अवाच्यं न। कथं वा वक्तुं शक्यते अवाच्यमिति? श्रुत्युक्तत्वं ब्रह्मणः वर्तते इति उच्यते, अवाच्यत्वमपि कथं भवति? अतः निर्गुणस्य ब्रह्मणः अवाच्यत्वं नास्ति। तत् कुत्र उक्तम्? श्वेताश्वतरोपनिषदि उक्तम्। एको देवः सर्वभूतेषु गूढः सर्वव्यापी सर्वभूतान्तरात्मा कर्माध्यक्षः सर्वभूतादिवासः साक्षी चेता केवलो निर्गुणश्च इति श्वेताश्वतरोपनिषदि उक्तम्। तत्र किम् उच्यते? एकः देवः एकः इत्यर्थः। देवः साक्षात् श्रीहरिः देवः विष्णुः एकः। एकः इत्यस्य मुख्यतमः प्रधानतमः इत्यर्थः, सर्वोत्तमः इत्यर्थः। सः कुत्र वर्तते? सर्वभूतेषु गूढः। सर्वभूतेषु सः अव्यक्तरूपेण वर्तते इत्यर्थः। सर्वव्यापी सर्ववस्तुष्वपि पूर्णरूपेण सः तत्र व्याप्तवान्। इदानीं सर्वभूतेषु अव्यक्तरूपेण निवसति इति एकः अर्थः। पुनः सर्वव्यापी इत्यस्य अर्थः कः? सर्वत्र व्याप्तवान्। एवञ्च उभयस्यापि शब्दस्य एकमेव अर्थः वा नैव, एक एव अर्थो वा नैव। सर्वभूतेषु गूढः इत्यस्य सर्वप्राणिषु भूतेषु सः गूढः अर्थात् गुह्यरूपेण वर्तते, बहिः न दृश्यते, अन्तर्यामी रूपेण वर्तते इति अर्थः। तदानीम् इदानीं पश्यतु, मदन्तर्यामी रूपेण विष्णुः वर्तते। एवञ्च
कुत्र वर्तते मदन्तर्यामि रूपेण मम इदं शरीरं वर्तते मच्छरीरे कुत्र निवसति हृदये निवसति इति वक्तुं शक्यते अथवा हृदये जीवः वर्तते जीवस्य अन्तः पुनः हरिः वर्तते इत्यपि वक्तुं शक्यते एवं चेत् पुनः उत्तरोत्तर किमुच्यते अतः एव सर्वव्यापी इत्युक्तम् तथैव न अर्थात् अस्माकं शरीरस्य एकस्मिन् प्रदेशे एव हरिः वर्तते इति न सर्वव्यापी न केवलं चेतनपदार्थेषु अचेतनपदार्थेषु अपि च पूर्णरूपेण अचेतनपदार्थं वा चेतनपदार्थं वा व्याप्यवृत्त्या सह आवृतः सन् तिष्ठति अर्थात् अस्माकं शरीरे अन्तर्यामी रूपेण वर्तते इति एकवारम् उक्तं भवतु नाम एवं चेत् अत्र नास्ति वा अत्र नास्ति वा हस्ते नास्ति वा शिरसि नास्ति वा इत्यादिकं प्रष्टुं शक्यते अतः अत्र नास्ति वा अत्र नास्ति वा हृदये वर्तते अन्तर्यामी रूपेण अत्र सर्वत्र अतः सर्वव्यापी इत्युक्तं सर्वत्र व्याप्तवान् अनुरेणु तृणकाष्ठ परिपूर्ण गोविन्द इति अणुषु रेणुषु काष्ठेषु तत्रापि एकस्मिन् स्थाने तस्य वासः इति न पूर्णरूपेण व्याप्तत्वरूपेण सः सर्वत्र तिष्ठति सर्वव्यापी सर्वभूत अन्तरात्मा च इति उक्तम् सर्वान्तर्यामी वर्तते सर्वभूतेषु गुह्यरूपेण कस्यचित् प्रदेशेऽपि वर्तते अन्तर्यामी वर्तते इत्यस्य अर्थः कः यद्यपि तदुच्यते पुनः अनन्तरं पुनः कर्माध्यक्षः अस्माभिः यद्यत् कर्म क्रियते तस्य सर्वस्यापि कर्मणः अयमेव विष्णुः एव स्वामी अतः कर्माध्यक्षः इत्यर्थः अनन्तरं सर्वभूताधिवासः पुनः एतदेव उच्यते सर्वभूतेषु अधिवसति पुनः सर्वभूतान्तरात्मा इत्युक्तं सर्वभूतेषु गूढः इत्युक्तं पुनः सर्वभूताधिवासः इत्यस्य अर्थः कः इति चेत् सर्वभूताधिवासः इत्यस्य अर्थः सः सर्वजीवेषु नियामकः इत्यर्थः सः साक्षी वर्तते सर्वमपि सः पश्यति चेता वर्तते ज्ञानरूपी वर्तते अनन्तरं केवलः जडदेह अभाववान् अस्माकं जीवः अस्माकं शरीरेपि अन्तः वर्तते तस्य देहः कः पाञ्चभौतिकः सर्वेषां प्रत्यक्षताङ्गतः इदं शरीरम् अथवा अयं देहः जीवस्य देहः इत्युच्यते परन्तु जीवः ज्ञानानन्दमयः देहः जडात्मकः तद्वदेव भगवतः पुनः देहः किं जडात्मकः देहः जडात्मकं शरीरं भगवतः विष्णोः वर्तते वा न इति चेत् न वर्तते अतः केवलः इत्युक्तम् केवलः इत्यस्य जडात्मक देहरहितः न खलु भगवतः प्रकृतो जातु देहः प्रकृतिनिर्मितः कश्चन देहः कदापि भगवतः नास्त्येव नास्ति किन्तु केवलं ज्ञानानन्दरूपत्वमेव सर्वावतारेषु सर्वदा सर्वत्रापि तादृशरूपमेव वर्तते श्रीकृष्णं दृष्टवान् वा न वा कृष्णं दृष्टवन्तः सर्वे तत्कालीनाः जनाः श्रीकृष्णस्य दर्शनं कृतवन्तः तदानीं श्रीकृष्णस्य स्वरूपं किम् इति चेत् ज्ञानानन्दमय शरीरवान् श्रीकृष्णः तदानीमपि एवञ्च ज्ञानानन्दमय शरीरत्वे कृष्णस्य अर्जुनेन वा धर्मराजेन वा अथवा भीमेन वा नकुलसहदेवादिभिः अथवा अन्यैः सर्वैरपि कथं वा द्रष्टुं शक्यते कृष्णः यतः ज्ञानानन्दमय शरीरं किल तस्य अतः तस्य स्पर्शनं कर्तुं कथं शक्यते प्राकृतवस्तूनां स्पर्शनम् अस्माकं भवति
प्राकृतवस्तूनां दर्शनं कर्तुं शक्यते कस्यापि ज्ञानस्य दर्शनम् अस्माकं न भवति भवत्सु अतीव ज्ञानं वर्तते किं मया द्रष्टुं शक्यते वा ज्ञानं तत् मूर्तपदार्थः न ज्ञानमिति तद्वदेव आनन्दस्वरूपः ज्ञानस्वरूपः इत्युच्यते एवञ्च ज्ञानानन्दमयत्वं ज्ञानानन्दमयः देहः तस्य इत्युक्ते तस्य देहस्य कथं वा दर्शनं भवितुमर्हति तस्य देहस्य स्पर्शनं कथं भवितुमर्हति प्राकृतभौतिकपदार्थानां स्पर्शनं दर्शनम् इत्यादिकं जायते एवञ्च श्रीकृष्णस्य कदापि प्राकृतशरीरं नास्ति इत्युच्यते एवञ्च कृष्णस्य दर्शनं कथं भवति इति प्रश्ने तदानीं भगवान् श्रीकृष्णः किं करोति यदा सः भूम्याम् अवतरितवान् कृष्णरूपतां स्वीकृतवान् तदानीं श्रीकृष्णः यद्यपि श्रीकृष्णस्य आत्मा ज्ञानानन्दमयः आत्मा शरीरं किं शरीरमपि ज्ञानानन्दमयमेव शरीरस्य आत्मनश्च तत्र अर्थात् परमात्मनश्च कश्चन भेदः नास्ति अतः भगवतः श्रीकृष्णस्य शरीरं नाम तत् ज्ञानानन्दमयस्वरूपमेव एवञ्च तस्य दर्शनं कथं स्पर्शनं कथम् अर्जुनः बहुवारं श्रीकृष्णस्य हस्तं गृहीतवान् तस्य भुजस्य उपरि स्वकीयहस्तं स्थापितवान् तत् कथं युज्यते ज्ञानानन्दमय शरीरस्य तस्य उपरि हस्तस्य प्रक्षेपणं कथं भवति तस्य करं कथं वा ग्रहीतुं शक्यते इत्यादि प्रश्नाः भवन्ति अतः उच्यते श्रीकृष्णः किं करोति प्राकृतदेहस्य स्पर्शनानन्तरम् अस्माकं यथा ज्ञानं भवति तादृशज्ञानं सर्वेषां जनानां तादृशमेव ज्ञानं भवेत् इति इच्छां कृत्वा इच्छां विधाय सर्वेषां जनानां मनसि ओ कृष्णं वयं दृष्टवन्तः इति ज्ञानं भवति यद्यपि ज्ञानानन्दमयदेहस्य श्रीकृष्णस्य दर्शनं कर्तुं न शक्यते बाह्यचक्षुषा अर्थात् ज्ञानमयचक्षुः यद्यागच्छति दिव्यं चक्षुः यदा आगच्छति तदानीमेव द्रष्टुं शक्यते अतः अनेन भौतिकचक्षुषा कृष्णस्य दर्शनमपि न भवति अनेनैव करेण हस्तेन कृष्णस्य स्पर्शनं कर्तुमपि न शक्यते परन्तु तत्काले ये विद्यमानाः जनाः अर्जुनादयः श्रीकृष्णं वयं स्पृष्टवन्तः स्पर्शनमस्माभिः कृतम् इत्येव उच्यते किल तत् कथम् इति चेत् तथा तेषां ज्ञानं भवेत् इति श्रीकृष्णः स्वयं तदानीं मोहं विस्तारयति अनेन मोहग्रस्ताः जनाः तदानीमपि श्रीकृष्णस्य रूपं वयं दृष्टवन्तः कृष्णस्य स्पर्शनं कृतवन्तः इति भावयन्ति केवलं न पुनः न दृश्यश्चक्षुषा सासौ न स्पृश्य स्पर्शनेन च इति श्रुतिरेव वदति अतः सर्वभूतादिवासः सर्वभूतेषु स्थित्वा नियामकरूपेण तिष्ठति सर्वानपि अयं पश्यति अयं ज्ञानस्वरूपी वर्तते जडदेहः अस्य नास्त्येव त्रिगुणेभ्यः अत्यन्तं दूरः जीवः कीदृशः सः त्रिगुणानां सम्पर्के वर्तते परन्तु भगवान् विष्णुः त्रिगुणशून्यः तदेव उक्तम् अत्र केवलः निर्गुणश्च इति उक्तम् निर्गुण इत्यस्य शब्दस्य अर्थः कः अद्वैतमते निर्गुण ब्रह्मा इति यदुक्तं तादृश निर्गुणरूपत्वं कृष्णस्य न
ಪ್ರಾಕೃತ ದೇಹಾದಿರಾಹಿತ್ಯಂ ಇತ್ಯರ್ಥಃ. एवञ्च प्राकृत देहादयः श्रीकृष्णस्य न सन्ति इत्येव अर्थः. श्वेताश्वतरोपनिषदि एतदुक्तम्. तदेव उच्यते एकः एको देवः इति वर्तते. एकः इत्यस्य अर्थः कः इति चेत् प्रधानः मुख्यः इत्यर्थः. सर्वभूतेषु गूढः इत्यस्य सर्वभूतेषु गुप्तरूपेण सह अवस्थितः इत्यर्थः. न केवलं भूतेषु सर्वव्यापी, केवलं भूतपदार्थेषु एकत्र किंचिदिव भगवान् विष्णुः वर्तते इति न ज्ञातव्यम्. सर्वत्रापि सर्वभूतेषु सर्वव्यापी च न सर्वभूतेषु स्थितिमात्रं सर्वभूत अंतर्यामी च. अतः सर्वभूतानाम् अयम् आश्रयः च सर्वं साक्षादीक्षते इति सर्वसाक्षी इत्युच्यते. एवञ्च अस्य सूत्रस्य एतावान् अर्थः वर्तते. एवञ्च सिंहवत् पुनः उत्तरत्र गतम् अस्माभिः, तथापि सिंहवत् अवलोकनं करोति. अतः सिंहावलोकन न्यायः इत्यर्थः. तेन किमुक्तम् इति चेत् एको देवः सर्वभूतेषु गूढः सर्वव्यापी सर्वभूतान्तरात्मा कर्माध्यक्षः सर्वभूतादिवासः साक्षी चेता केवलो निर्गुणश्च इति. तत्र निर्गुणब्रह्मणः एव एतत् सर्वम् मुक्तम् इति ज्ञातव्यम्. एवञ्च जड ज्ञानस्वरूपी वर्तते. जडदेहः त्रिगुणदोषेभ्यः सः अत्यन्तं भिन्न एव इत्यर्थः. अतः एक इत्यस्य अर्थः कः? एकः इत्यस्य तत्र प्रधानः, एकः इत्यस्य प्रधानः इत्यर्थः. सर्वभूतेषु गुप्ततया अवस्थितः, न केवलं भूतेषु सर्वव्यापी चराचरात्मक प्रपंचे अस्मिन् सर्वत्रापि तिष्ठति. अयं सर्वभूतान्तर्यामी अध्यक्षः सर्वभूतानाम् आश्रयः वर्तते. सर्वं साक्षात् ईक्षते इति सर्वसाक्षी. अत्रैव तदुच्यते. सर्वं साक्षात् ईक्षते, साक्षात् सः सर्वं ईक्षते केवलम्. अतः साक्षी. चेता इत्यस्य अर्थः कः? ज्ञानरूपः इत्यर्थः. केवलः इत्यस्य अर्थः कः? केवलः शुद्धः इत्यर्थः. जड अरहितः, जडरहितः इत्यर्थः. एवञ्च जडरहितः इत्यस्य अयं शब्दः अत्र प्रयुक्तः. केवलः इत्यस्य जड अमिश्रः इत्यर्थः. निर्गुणः इत्यस्य अर्थः कः? साक्षी चेता केवलो निर्गुणश्च इति वर्तते. निर्गुण इत्यस्य अर्थः कः? निर्गुणः सत्त्वादिगुणहीनः इति श्रुतौ निर्गुणस्य श्रुतत्वाच्च. अतः एव निर्गुणस्य श्रुतत्वाच्च इत्येव अर्थः. न असौ अशब्दः इत्यर्थः. तस्मात् किम् इति चेत् कथमपि न असौ अशब्दः, अशब्दत्वं तस्मिन् नास्ति, अवाच्यत्वं नास्ति. किन्तु सकलशब्दवाच्यत्वं भगवतः विष्णोः वर्तन्ते इत्येव प्रतिपादितम्. अतः ओम श्रुतत्वाच्च ओम इति वर्तते. श्रुतत्वेपि अशब्दः किं न स्यात्. यद्यपि पैङ्गिश्रुतौ एतदुक्तम्, ब्रह्म अवाच्यं कुतो न भवेत्. ब्रह्म तदेव ब्रह्म इत्युक्तम् आम् अंगीक्रियते, परन्तु तत्र अशब्दः श्रुतोपि अशब्दः
किं न स्यात् इति प्रश्नः क्रियते। सः शब्दवाच्यं वस्तु न भवति इति कथं वा वक्तुं शक्यते? न हि अशब्दः श्रूयते इति उक्तम्। यः अशब्दः भवति येन केनापि शब्देन यदि निर्गुणं ब्रह्म वाच्यं न भवति तर्हि वेदः वेदात् अयं शब्दः कदापि न बहिरागच्छति। अतः वेदेन श्रुतम् इदं वेदेन श्रुतं वर्तते। अतः श्रुतत्वेपि अशब्दः किं न स्यात् इति चेत् न हि अशब्दः श्रूयते। यः अशब्दः भवति सः श्रोतुमपि नैव शक्नोति इत्यर्थः। एवञ्च अशब्दस्यापि ब्रह्मणः लक्षणया श्रुतत्वं किं न स्यात् इति पुनः उत्तरत्र यद् वक्तव्यं तत्सर्वम् उच्यते। हरये नमः।